श्रीमद् रामायणे सुन्दरकाण्डे चतुर्दशः सर्गः। समुहूर्तम् इव ध्यात्वा मनसा चाधिगम्यता अवप्लुतो महातेजः प्राकारं तस्य वेश्मनः स तु संहृष्टसर्वाङ्गः। प्राकारस्थो महाकपिः पुष्पिदाग्रान् वसन्तादौ ददर्श विविधान् द्रुमान् सालानशोकान् भव्यां च चम्पकां च सुपुष्पितान् उद्दालकान् नागवृक्षान् चूतान् कपिमुखान् अपि अताम्रवनसंच्छन्नां लताशतसमावृतां यामुक्तैव नाराचः कुप्लुवे वृक्षवाटिकां स प्रविश्य विचित्रां तां विहगैरभिनादितां राजदैकाञ्चनैश्चैव पादपैः सर्वतो वृता विहगैर्मृगसङ्गैश्च विचित्रां चित्रकाननाम् उदिदादित्यसङ्काशां ददर्श हनुमान् कपिः वृतां नानाविधैर्वृक्षैः पुष्पोबकफलोबकैः कोकिलैः भृङ्गराजैश्च मत्तैर्नित्यनिषेवितां प्रहृष्टमनुजे काले मृगपक्षिसमाकुले मत्तबर्हिणसङ्घुष्टां नानाद्विजगणायुतां मार्गमानोवरारोहां राजपुत्रीम् अनिन्दितां सुखप्रसुप्तान् विहगान् बोधयामास वानरः। उत्पतद्भिर्द्विजगणैः पक्षैः सालाः समाहताः अनेकवर्णाः विविधाः मुमुचुः पुष्पवृष्टयः पुष्पावकीर्णः शुशुभे हनुमान् मारुतात्मजः अशोकवनिका मध्ये यथा पुष्पमयो गिरिः दिशः सर्वा प्रधावन्तं वृक्षषण्डगतं कपिं दृष्ट्वा सर्वाणि भूतानि वसन्त इति मेनिरे वृक्षेभ्यः पतितैः पुष्पैः अवकीर्णा पृथक्विधैः रराजवसुधा तत्र प्रमदेव विभूषिता तरस्विना ते तरवः तरसाभिप्रकम्बिताः कुसुमानि विचित्राणि मुमुचुः कपिना तदा निर्दूतपत्रशिखरा शीर्णपुष्पफलाद्रुमाः निक्षिप्तवस्त्राभरणाः धूर्ता इव पराजिताः हनूमता वेगवता कम्पितास्तेन गोत्तमाः पुष्पपर्णफलान्याशु मुमुचुः पुष्पशालिनः विहङ्गसङ्घैः हीनास्ते स्कन्धमात्राश्रया द्रुमाः बभूरगमाः सर्वे मारुतेनेव निर्धुताः निर्धूतकेशी युवतिः यथा मृदितवर्णका निष्पीतशुपदन्तोष्ठी नखैर्दन्तैश्च वीक्षता तथा लाङ्गूलहस्तैः च चरणाभ्यां च मर्दिता बभूवाशोकवनिका प्रभग्नवरपादपा महालतानां दामानि व्यधमत्तरसा कपिः यथा प्रावृषिविन्ध्यस्य मेघजालानि मारुतः स तत्र मणिभूमिश्च राजदीश्च मनोरमाः तथा काञ्चनभूमिश्च ददर्श विचरन् कपिः वापी च विविधाकाराः पूर्णाः परमवारिणा महार्हैर्मणिसोपानैः उपपन्नास्ततस्ततः मुक्तप्रवालसिकताः पाटिकान्तरकुट्टिमाः काञ्चनैस्तरुभिश्चित्रैः तीरजैरुपशोभिताः पुल्लपद्मोत्पलवानाः
चक्रवाकोपकूजिताः नत्यूहर्दसंगुष्टाः हंससारसनादिताः दीर्घाभिर्द्रुमयुक्ताभिः सरिद्भिश्च समन्ततः अमृतोपमतोयाभिः शिवाभिरुपसंस्कृताः लताशतैरवतताः सन्तानकुसुमावृताः नानागुल्मावृतघनाः करवीरकृतान्तराः तदोम्बुदरसङ्काशं प्रवृद्धशिखरं गिरिं विचित्रकूटं कूटैश्च सर्वतः परिवारितं शिलागृहैरवततं नानावृक्षैः समावृतं ददर्श हरिशार्दूलो रम्यं जगति पर्वतं ददर्श च नगात् तस्मात् नदीं निपतितां कपिः अङ्कादिव समुत्पत्य प्रियस्य पतितां प्रियां जले निपतिताग्रैश्च पादपैरुपशोभितां वार्यमाणामिव क्रुद्धां प्रमदां प्रियबन्धुभिः पुनरावृत्ततोयां च ददर्श स महाकपिः प्रसन्नामिव कान्तस्य कान्तां पुनरुपस्थितां तस्या दूराच्च पद्मिन्यो नानाद्विजगणायुताः ददर्श हरिशार्दूलो हनुमान् मारुतात्मजः कृत्रिमां दीर्घिकां चापि पूर्णां शीतेन वारिणाः मणिप्रवरसोपानां मुक्तासिकतशोभितां विविधैर्मृगसङ्गैश्च विचित्रां चित्रकाननां प्रासादैः सुमहद्भिश्च निर्मितैर्विश्वकर्मणा कृत्रिमैः काननैश्चापि सर्वतः समलङ्कृताम् एकेचित् पादपास्तत्र पुष्पोपकफलोपकफलोपगाः विचित्रा संवृता वृक्षाः प्रदीप्ता इव सर्वतः पुन्नागाः सप्तपर्णाश्च चम्पकोत्तालकास्तथा सच्छत्रास विदर्तिकाः सर्वे सौवर्णवेदिकाः लताप्रदानैर्बहुभिः पर्णैश्च बहुभिर्वृतां काञ्चनीं शिंशपाम् एकां ददर्श हनुमान् कपिः वृतां हेममयीभिस्तु वेदिकाभिः समन्ततः सोपश्यत् भूमिभागां च गर्तप्रस्रवणानि च सुवर्णवृक्षान् अपरान् ददर्श शिखिसन्निभान् तेषां द्रुमाणां प्रभया मेरोरिव दिवाकरः अमन्यत तदा वीरः काञ्चनोऽस्मीति वानरः तां काञ्चनैस्तरुगणैः मारुतेन च द्विजितां किङ्किणीशतनिर्घोषां दृष्ट्वा विस्मयमागमत् सपुष्पिदाग्रां रुचिरां तरुणाङ्कुरपल्लवां तमारुह्य महाबाहुः शिंशपां पर्णसंवृतां तामारुह्य महाबाहुः शिंशपां पर्णसंवृताम् इतो द्रक्ष्यामि वैदेहीं रामदर्शनलालसाम् इदच्छेदश्च दुःखात्तां सम्पदन्तीं यदृच्छया अशोकवनिका चेयं दृढं रम्या दुरात्मनः चम्पकैश्चन्दनैश्चापि बकुलैश्च विभूषिता इयं च नलिनी रम्या द्विजसङ्घनिषेविता इमां सा राममहिषी ध्रुवं येष्यति जानकी सा रामा राममहिषी राघवस्य प्रिया सती वनसञ्चारकुशला ध्रुवमेष्यति जानकी अथवा मृगशापाक्षी वनस्यास्य विचक्षणा वनमेष्यति सा येः रामचिन्तानुकर्षिता
रामशोकाभिसन्तप्ता सा देवी वामलोचना वनवासे रता नित्यं एष्यते वनचारिणी वनेचराणां सततं नूनं स्पृहयते पुरा रामस्य दयिता भार्या जनकस्य सुता सती सन्ध्याकालमनाश्यामा ध्रुवमेष्यति जानकी नदीं चेमां शिवजलां सन्ध्यार्ते वरवर्णिनी तस्याच्चाप्यनुरूपेयम् अशोकवनिका शुभा शुभाया पार्थिवेन्द्रस्य पत्नी रामस्य सम्मता यदि जीवति सा देवी ताराधिपनिभानना आगमिष्यति सावश्यम् इमां शिवजलां नदीम् एवं तु मत्वा हनुमान् महात्मा प्रतीक्षमानो मनुजेन्द्रपत्नीम् अवेक्षमानश्च ददर्श सर्वं सुपुष्पिते पर्णगणे निलीनः इत्याशे श्रीमद् रामायणे सुन्दरकाण्डे 14 सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आंजनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।